Started. Right. Chapter 1, Prathamodhyayah, from shloka number 72. Indraji, you want to go after me? Sure, Guruji. Brahmovacha. 3 times. Brahmovacha. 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 Tvam swaha tvam swadha tvam hi. Tvam swaha tvam swadha tvam hi. Tvam swaha tvam swadha tvam hi. Vashatkara swaratmika. Vashatkara swaratmika. Vashatkara swaratmika. Vashatkara swaratmika. Tvam swaha tvam swadha tvam hi. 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 Vashatkara swaratmika. Sudha tvamakshare nitye tridha matratmika stita. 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 Ardhamatra stitha nitya yanucharya viseshatah. Ardhamatra stita nitya yanucharya viseshatah. Ardhamatra stita nitya yanucharya viseshatah. Ardhamatra stita nitya yanucharya viseshatah. Tvameva sandhya savitri tvam devi janani para. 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 Tvayaitat dharyate vishvam tvayaitat srijyate jagat. Tvayaidaddharyate vishvam tvayaitat-srujyate jagat. Tvayaidaddharyate vishwam tvayaitat-srujyate jagat. Tvayaidaddharyate vishwam tvayaitat-srujyate jagat. Tvayaitat palyate devi tvamatsyante cha sarvada. Tvayaitat palyate devi tvamatsyanते च सर्वदा. Tvayaitat palyate devi tvamatsyanते च सर्वदा. Tvayaitat palyate devi tvamatsyanते च सर्वदा. Visrishtau srishti rupatvam stiti rupa cha palane. Visrishtau srishtirupatvam stitirupa cha palane. Visrishtau srishtirupatvam stitirupa cha palane. Visrishtau srishtirupatvam stitirupa cha palane. Tata samhriti rupante jagatosya jaganmaye. तथा संहृति रूपान्ते जगतोस्य जगन्मये. तथा संहृति रूपान्ते जगतोस्य जगन्मये. तथा संहृति रूपान्ते जगतोस्य जगन्मये. महाविद्या महामाया महामेधा महास्मृतिः. महाविद्या महामाया महामेधा महास्मृतिः. महाविद्या महामाया महामेधा महास्मृतिः. महाविद्या महामाया महामेधा महास्मृतिः. महामोहा च भवति महादेवी महेश्वरी. महामोहा च भवति
महादेवी महेश्वरी महामोहा च भवती महादेवी महेश्वरी महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी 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 कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा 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 लज्जा पुष्टिस्तथा तुष्टिस्त्वं क्षान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च The reason why Shanti, we are saying as Shantihi, although it comes in the middle of a line, is because it is followed by the Akshara Ksha. So wherever this happens, we will pronounce the Visarga explicitly, unlike in other places. That is the reason why we are saying Lajja Pushtis Tata Atushtis Tvam Shantihi Shantire Vacha. Otherwise, we would have said it as Lajja Pushtis Tata Atushtis Tvam Shantik Shantire Vacha. We would have not pronounced the Visarga explicitly. Just because it is followed by the letter Akshara Ksha, this rule is being followed. Oh, okay, Guruji. Kadgini Shulini Gora Gadini Chakrini Tata खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंकिनी चापिनी भाण बुशुंडी परिगायुधा शंकिनी चापिनी बाण भुषुंडी परिघायुधा शंकिनी चापिनी बाण भुषुंडी परिघायुधा शंकिनी चापिनी बाण भुषुंडी परिघायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद्वस्तु सदसद्वाकिलात्मिके यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके
तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्यत्ति यो जगत् यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः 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 विष्णुः शरीरग्रहणमहमीशानमेव च विष्णुः शरीरग्रहणमहमीशानमेव च विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वै रुधारैर्देवि संस्तुता सा त्वमित्थं प्रभावैस्वै रुदारैर्देवि संस्तुता सा त्वमित्थं प्रभावैस्वै रुदारैर्देवि संस्तुता सा त्वमित्थं प्रभावैस्वै रुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु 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 बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच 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 एवं स्तुता तदा देवी तामसी तत्र वेदसा एवं स्तुता तदा देवी तामसी तत्र वेधसा एवं स्तुता तदा देवी तामसी तत्र वेधसा एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्ताय निहन्तुं मधुकैटभौ
विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्ततो रसः नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शनेतस्तौ ब्रह्मणो व्यक्तजन्मनः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्तौ जगन्नाथस्तया मुक्तो जनार्दनः उत्तस्थौ जगन्नाथस्तया मुक्तो जनार्दनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सद्ददृशे च तौ एकार्णवे हि शयनात् ततः सतदृशे ततः सद्ददृशे च तौ ततः सत्तदृशे च तौ ततः सत्तदृशे च तौ ततः सत्तदृशे च तौ एकार्णवे हि शयनात् ततः सत्तदृशे च तौ एकार्णवे हि शयनात् ततः सत्तदृशे च तौ एकार्णवे हि शयनात् ततः सत्तदृशे च तौ मधुकैटभौ दुरात्माना वतिवीर्यपराक्रमौ Guruji, here it shows Krodha Rakte Kshanavatum. एकार्णवे हि शयनात् ततः सद्ददृशे च तौ मधुकैटभौ That's the second line in that shlokam. 92, the first line is Madhukaitabho Duratmana Vati Virya Parakramau. The second line is Krodha Rakte Kshana. It starts. Yeah, actually, in this book, that first line was not there. Yeah, can I write it down, Guruji, Yeah. when you say Madhukaitabhau. Madhukaitabhau. Yes. Duratmana. Duratmana. Yes, Guruji. Ativirya parakramau. Ativirya parakramau. Parakramau. Madhukaitabhau duratmana ativirya parakramau. Madhukaitabhau duratmana ativirya parakramau. Madhukaitabhau duratmana ativirya parakramau. क्रोधरक्ते क्षणा वक्तुं ब्रह्माणं जनितोद्यमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ yes क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः
समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामायाविमोहितौ तावप्यतिबलोन्मत्तौ महामायाविमोहितौ तावप्यतिबलोन्मत्तौ महामायाविमोहितौ तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोऽस्मत्तो व्रियतामिति केशवम् उक्तवन्तौ वरोऽस्मत्तो उक्तवन्तौ वरोऽस्मत्तो उक्तवन्तौ वरोऽस्मत्तो उक्तवन्तौ वरोऽस्मत्तो उक्तवन्तौ वरोऽस्मत्तौ व्रियतामिति केशवम् व्रियतामिति केशवम् व्रियतामिति केशवम् व्रियतामिति केशवम् श्रीभगवानुवाच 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 भवेतामद्य मे तुष्टौ मम वद्यावुभावपि भवेतामद्य मे तुष्टौ मम वध्यावुभावपि भवेतामद्य मे तुष्टौ मम वध्यावुभावपि भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येण वरेणात्र एतावद्दिवृतं मया किमन्येन वरेणात्र एतावद्धिवृतं मया किमन्येन वरेणात्र एतावद्धिवृतं मया किमन्येन वरेणात्र एतावद्धिवृतं मया ऋषिरुवाच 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 वञ्चिताभ्यामिति तथा सर्वमापोमयं जगत् वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वी सलिलेन परिप्लुता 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 ऋषिरुवाच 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 ततेत्युक्त्वा भगवता शङ्खचक्रगदाभृता तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता
कृत्वा चक्रेण वैचिन्ने जगने शिरसि तयोः कृत्वा चक्रेण वैचिन्ने जघने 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 शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् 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 प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ श्रीजगदम्बार्पणमस्तु प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ श्री जगदम्बार्पणमस्तु ऐं ॐ श्री जगदम्बार्पणमस्तु ऐं ॐ श्री जगदम्बार्पणमस्तु Okay, so for the last one, for these aksharas, generally after you do Bhuya Shrunu Vadami Te Aim Om Shri Jagadanbarpanamastu, that is how it needs to be done. Okay, Guruji. प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ श्री जगदम्बार्पणमस्तु प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ श्री जगदम्बार्पणमस्तु प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ श्री जगदम्बार्पणमस्तु. Thank you. Yeah, Bhavana ji, you can go next. ब्रह्मोवाच Go ahead. ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वम् अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा Okay. लज्जा So, पृष्टिस् for this line, usually you break it here. Tvam Shris, Tvam Ishwaris, Tvam Hris, Tvam Buddhir Bodha Lakshana. So, Tvam Shri, Tvam Ishwari, Tvam Hri. So, it is broken like that. Tvam Shris, Tvam Ishwari, Tvam Hris, Tvam Buddhir Bodha Lakshana. Okay. त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा
त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पृष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाणभुषुण्डी परिघायुधा शङ्किनी चापिनी बाणभुषुण्डी परिघायुधा शङ्किनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी ओके Tari. sorry so twati sundari Correct. yeah saumya saumyatara shesha saumyebhyastvati sundari saumya saumyatara shesha saumyebhyastvati sundari para paranam parama tvameva parameshwari yaccha kinchit क्वचिद् वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत् स्रष्टा जगत्पात्यति यो जगत् यया त्वया जगत् स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः स ददृशे च तौ One second. एकार्णवे हि शयनात् ततः स ददृशे च तौ Good. Yeah. मधु sorry No, proceed. okay You have to break sentences. Ekarnavehi shayanat tata saddadrishe chatau. एकार्णवे हि शयनात् ततः सद्ददृशे च तौ The he is a Madhu. small he. So, ekarnavehi shayanat. एकार्णवे हि शयनात् ततः सद्ददृशे च तौ एकार्णवे हि शयनात् ततः सद्ददृशे च तौ एकार्णवे हि शयनात् ततः सद्ददृशे च तौ मधुकैटभौ दुरात्माना अतिवीर्यपराक्रमौ क्रोधरक्तेक्षणावत्तुं ब्रह्माणं जनितोद्यमौ मधुकैटभौ दुरात्माना अतिवीर्यपराक्रमौ क्रोधरक्तेक्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवम्
श्रीभगवान् उवाच भवेता मध्यमे तुष्टौ मम वध्याबुभावपि किमन्येन वरेत् नात्र एतावद्धिवृतं मया किमन्येन किमन्येन वरेणात्र एतावद्धिवृतं मया। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वी सलिलेन परिप्लुता। ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ऐं ॐ श्री जगदम्बार्पणमस्तु। Okay. So the last line, as I said, it goes like this. So Bhoja Shrunu Vadamite Aim Om. The sentence doesn't end after Vadamite, and Aim and Om are not to be separated. So it is to be very close to each other. So Bhoja Shrunu Vadamite Aim Om Shri Jagadarpanamastu. It goes like this. एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ऐं ॐ श्री जगदम्बार्पणमस्तु।